ओम नमो ब्रह्मदिभ्यो ब्रह्मविद्या संप्लब्धाय करेभ्यो वंश ऋषेभ्यो नमो गुरुभ्यः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धोकं वटकत्रयं पदयों दूतिक्रमं मण्डलं विराध्यस्तचतुष्कषष्टिनवकं वीरावळि पञ्चकं श्रीमन्मालिनी श्रीमन्त्रराजसहितं वन्दे गुरोर्मण्डलं वन्दे गुरुपदध्वंसमः वाग्मानसगोचरं रक्तशुक्लप्रभामिश्रमतर्क्यं त्रैपुरं महाः ब्रह्मलोकात् शेषादालोकलोकपर्वतात् ये सन्ति ब्राह्मणा देवास्तेभ्यो नित्यं नमो नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। सर्वतन्त्रस्वतन्त्राय सदाततात्माद्वैतवेदिने श्रीमते शङ्करार्याय वेदान्तगुरवे नमः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तो पुनः पुनः। नारायणं पद्मभवं वसिष्ठशक्तिश्च तत्पुत्रपराशरश्च व्यासं सुखं गौडपदं महान्तं गोविन्दीयमीन्द्रमद्यास्य शिष्यं श्रीशङ्कराचार्यमदास्य पद्मपादं च हस्तामलकशिष्यं तं तोटकं वार्तिकारामन्यानस्मद्गुरून् सन्ततमानतोऽस्मि। जगतां गुरवो नित्यं शङ्कराचार्यरूपिणः स्मरणे मोक्षदातारः कामकोटिमठेश्वराः रक्तान्नस्पृहणीया दीर्घनयनं स्वाकुचितब्रोलतं हासस्मेरमुदारफालफलकं स्वोच्छत्कपोलारुणं श्रीकर्णं सुनयनं सुचारुवदनं पूर्णेन्दुं बिम्बानानं वन्दे श्रीगुरुमूर्तिमिन्दुमकुटं श्रीकामपीठाधिपं ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्याधिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदा साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशातृस्य मनस्सात्मार्थानमुपक्रमे यन्नित्वा कृताकृत्वा स्यन्तस्तमामि गजाननं सूर्यसोमयमाः कालो महाभूतानि पञ्च च एते शुभाशुभेष्येषु कर्मणो नवसाक्षिणः श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणस्थितां वागीशादिसमस्तभूतजननीं मध्ये शिवाकारके कामाक्ष्यं करुणारसार्णवमहीं कामेश्वराङ्कास्थितं काक्ष्यं चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे शुद्धस्फटिकसङ्काशं सच्चिदानन्दविग्रहं दातारं सर्वकामानां कामेश्वरमुपास्महे। कामेश्वरीं परामीठे कादाहादिस्वरूपिणीं मातृकावर्णलिप्ताग्नं श्रीचक्रमध्यगाम्
ब्राह्मे मुहूर्ते चोत्थाय शुचिर्भूता हस्तापादौ च प्रक्षाल्य अन्यवस्त्रं परिवेय्य तत्त्वैराचम्य रश्मिमालां जपेत् ब्रह्मरन्ध्रे कर्णिकामध्ये सिंहासनस्योपरि भगवन्तं हनुमन्तं ध्यात्वा ब्रह्मरन्ध्रे हनुमध्यानं ध्यायोन्मूर्तिसिताम्भोजे सहस्रदलसंयुते सर्वान्तर्यामिनं देवं भगवन्तं सनातनं प्रातः शिरसि शुक्लाब्धे दिनेत्रं त्रिभुजं गुरुं वराभयकरं शान्तं स्मरेत्तुं श्रीगुरुं विभुम् आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधरूपं योगेन्द्रमीढ्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहां भजम् ॐ गुं गुरवाये नमः मूर्तिन्नत्वा ॐ गं गणपतये नमः दक्षिणभुजे ॐ क्षं क्षेत्रपालाय नमः वामभुजे ॐ सं सरस्वत्यै नमः दक्षांसे ॐ पं परमात्मने वामांसे पंचोपचारैरभ्यर्च्य स्वस्तिकासने उपविश्य षट्चक्रभावानां कृत्वा सूर्योऽद्यः सूर्योदयमारभ्य सूर्योदयपर्यन्तं मया कृतं षट्शताधिकैकविंशतिसहस्रसङ्ख्याकं विश्वासात्मकम् अजपाजपं मूलाधारस्थगणपतये शक्तिं निवेदयामि नमः स्वादिष्ठानां षट्सहस्रं निवेदयामि नमः मणिपूरस्थविष्णवे षट्सहस्रं निवेदयामि नमः अनाहतास्तरुद्रायं षट्सहस्रं निवेदयामि नमः विशुद्धिस्ताजीवात्मने एकसहस्रं निवेदयामि नमः अज्ञानान्धपरमात्मने एकसहस्रं निवेदयामि नमः ब्रह्मरन्ध्रस्ते गुरवे एकसहस्रं निवेदयामि समुद्रमे कले देवे पर्वस्थन्मण्डले विष्णुपत्नीं नमस्तुभ्यं पादस्पर्शां क्षमन्व मे विष्णुपत्नीं नमस्तुभ्यं पादस्पर्शां क्षमस्व मे इति भूमिं नत्वा बृहद्बहिर्याम्यां ऋषिदेशं गत्वा शौचस्थानं प्राप्य उत्तिष्ठो ऋषयो देवाः गन्धर्वाः यक्षराक्षसाः परितस्य जतां स्थानं विण्मूत्रोत्सर्जनाय मे इति तृणेरुध्वास्य मृत्तिकाय जलेन च यदाविधिं शौचं कृत्वा